श्रीमन्मङ्गलदेवता सकलसृष्ट्यादिक्रियाकारिणी सर्वैश्वर्यमयी शिवां प्रकृतिमानन्दैकसन्धायिनी श्रीनारायणमानसाब्जनिलया श्रीनारायणमानसाब्जनिलया वैकुण्ठचित्तानुगा भास्वत्यादिमरूपिणी शुभमहालक्ष्मी सदा भावये सदा भावये। पूर्णं ददाते मदव्यासानीते एकदा ब्रह्मण उपहरते एकदैव यजमान आयुस्तेजो दधाति। आवाहितदेवताभ्यो नमः। नीराजनं दर्शयामि। नीराजनान्तरे शुद्धात्मनीयं समर्पयामि। परमपत्र पुष्पाक्षतानि समर्पयामि। रक्षां धारयामि। नमस्करोमि। हर नमः पार्वती पतये। नमस्कार हर हर महादेव। शरणं मम तस्मात् काम्य भावेन रक्ष रक्ष परमेश्वर रक्ष रक्ष ग्रहाधिपा आत्मप्रदक्ष नमस्कारान् समर्पयामि। अनेन आचरित पूजनेन भगवान् सर्वात्मकः आवाहित देवता सुप्रेता सुप्रसन्ना वरदा भवन्तु। एतत्फलं श्री परमेश्वरार्पणमस्तु। तदङ्गा भवानी शंकर स्वामी देवता प्रीत्यर्थं शिवं शान्तं जगन्नाथं लोक अनुग्रह कारणं शिवमेकं परं वन्दे शिकाराय नमो नमः। वाहनं वृषभो यस्य वासुकी कंठभूषणं वामे शक्ति धरं वन्दे वकाराय नमो नमः। ओम सद्योजातं प्रपद्यामि सद्योजाताय वै नमो नमः। भवे भवेनाति भवे भवस्वमान् भवोद्भवाय नमः। वामदेवाय नमो। सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिः ब्रह्मणोऽधिपतिः ब्रह्मा। शिवो मे अस्तु सदा शिवो तामग्निवर्णान् तपसा ज्वलन्तीं लिङ्गे ॐ भूर्भुवस्वः। भवानी शङ्करमावाहयामि स्थापयामि पूजयामि। मुखे आचमनीयं समर्पयामि। औपचारिकस्नानम्। शिखायै वशत निरोध पशुबन्धात्मने कवचायुं ज्योतिष्ठोमात्मने नेस्तनम्। आपाताल नवस्तरान्त भुवन ब्रह्माण्डमा विस्फुरत् ज्योतिस्फाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवान्तामृतैः हिमरुचा भासमाना भुजङ्गैः कण्ठे कालाक्षवर्तात्कलितशङ्कराच्छण्डकोदण्डहस्ताः रुद्राश्रे रुद्रसूक्त प्रकटित विभवान प्रयच्छन्। नमस्तमे तदस्तमे श्वन्तमे महत्तमे संयत्तमे ज्ञातन्तमे स्तोत्रमे प्रदोत्रमे धीरन्तमे लेष्टामृतन्तमे उदन्तमे यक्षन्तमे नामयत्तु అహం భజే అత మీరు ఇక్కడ ఉద్దరణ ఉంది కదా అందులో ఉండే నీళ్లు వేసుకోండి. మీరు ఘోషంగం అక్కడ మీరు పెట్టండి. नमस्ते रुद्रमन्यव उदोतैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यां तते नमः। यात ईश शिवतमा शिवं बभूव ते तनुः
शिवाचरव्या जातवतया नो रुद्रमया याते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवाशन्तमया करिषन्ताभिजाकशीः यामिशङ्करिषन्त हस्ते विवर्षस्तवे शिवाङ्गिरित्रतां कुरुमाहि गुंसे पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्छा वदामसे यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत् अद्य वोचदधिभक्ता प्रथमो दैव्याभिषक् अहेगश्च सर्वाञ्जम्भयन् सर्वाश्च यातु धान्यः असव्यस्ताम्रो अरुणमुत बभ्रुस्सु मङ्गलः ये चैवागं रुद्रा अभिदो दिक्षुष्टिताः सहस्रशो वैशागं हेड एमहे असव्यो वसत्पतिनीलग्रेवो विलोहितः उतैनं गोपा अदृशन् मंगलमंबुजवासिने मंगलदायिने मंजुगते मतिमलहारिणि मंजुळभाषिणि मन्मथदात विनोदरते मुनिजनपालिनि मौक्तिकमालिनि सद्गुणवर्षिणि साधुनुते जय जय हे मधुसूदन मोहिनि मोदविदायिनि वेदनुते कलिमलहारिणि कामितदायिनि कान्तिविदायिनि कान्तहिते कमलतलोपम कम्रपदद्वय सिञ्चितनूपुरनादयुते कमलसुमालिनि काञ्चनहारिणि लोकसुदेशिनि कामिनुते जय जय हे मधुसूदन मोहिनि मोदविदायिनि वेदनुते कुवलयमेचकनेत्रकृपाकरि पालित संश्रुत भक्तकुले गुरुवर शङ्कर सन्नुत तुष्टि सुवृष्ट सुहेम मयामलके रविकुलवारिधि चन्द्र समाधर मन्त्रगृहीत सुपाणितले जय जय हे मधुसूदन मोहिनि मोदविदायिनि वेदनुते कुलललना कुललालितलोल विलोचन पूर्ण कृपा कमले जलतलकावळि वारित मध्यक चन्द्र सुनिर्मल बालतले मणिमय भासुर कर्ण विभूषण कान्ति परिष्कृत कण्ठतले जय जय हे मधुसूदन मोहिनि मोदविदायिनि वेदनुते सुरगणदानव मण्डल शोभित सागर सम्भव दिव्यदनो सकल सुरासुर देव मुनीरदिहाय च दोष त्रिसाहिरमे गुणगण वारिधि नागम घोरसि तत्त सुमावळि जातमुते जय जय हे मधुसूदन मोहिनि मोदविदायिनि वेदनुते कनककटोपम कुङ्कुम शोभित हार सुरञ्जित दिव्यकुचे कमलज पूजित कुङ्कुम पङ्किल कान्त पदद्वय तामरसे करकृत कञ्ज सुमेकटि वेदधुकूल मनोहर कान्तिवृते जय जय हे मधुसूदन मोहिनि मोदविदायिनि वेदनुते
वर्धनवीजनवन्दन सम्मुदिते निजरमणारुण पाद सर्वारुगमधन कल्पन दोषयुते जय जय हे मधुसूदन मोहिनि मोद विदायिनि वेदनुते दिनमणि सन्निभ दीप सुदीपित रत्न समावृत दिव्य गृहे सुदधन धान्य मुगापित लक्ष्म्यपि संवृत कान्त गृहीत करे निजवन पूजन दिव्य सुवाचन वन्दन कल्पित भद्रमुते जय जय हे मधुसूदन मोहिनि मोद विदायिनि वेदनुते मम हृदि वासपरा भवता श्रीमहागणाधिपतये नमः प्रणो देवी सरस्वतीवाजेभिर्वाजिनीवती स्वाहा माधवाज स्वाहा गोविन्दाय नमः पत्न्या सह प्राणानायम्य आजम्य केशवाय स्वाहा यज्ञेश्वरं ध्यायामि కూర్చోవాలా అటు ఎండ కొడుతుంది మీకు ఎండ కొడుతుంది కూర్చోండి కొంచెం ఉదాశనే నమః उदाशिने नमः कृष्णवर्त्मने नमः देवमुखाय नमः वैश्वानराय नमः जातवेदे नमः मध्ये श्री यज्ञपुरुषाय नमः सोमाय स्वाहा सोमायदं नमः एकं द्वे त्रीणि चत्वारि अदैते पोगो चिन्नदि सर उद्देशत्यागः ओम श्रीं ह्रीं क्लीं ग्लौं गङ्गणपतये वरवरदु सर्वजनं मे वरमालय स्वाहा स्वाहा महागणपति प्रसाद सिद्धिरस्तु ఇంకా ఎక్కువ గణపతి హోమం చేశాం కాబట్టి ఒక స్వాహ కర్మ ఆత్మ ओम सूर्याय नमः ओम आसत्येन स वर्तमानो निवेशेन नमृतमर्तिं च हिरण्येन सवितार्थेन देवो यात् भुवना विपश्यन् स्वाहा నేను వేసిన వెంటనే వేసేప్పుడు మీరు కూడా ఓం ఆసత్యేన వర్తమానో నివేశన్ నమృతమర్తిం च हिरण्येन सवितार्थेन देवो यात् भुवना विपश्यन् स्वाहा आसत्येन स वर्तमानो निवेशेन आसत्येन स वर्तमानो निवेशेन नमृतमर्तिं च हिरण्येन सवितार्थेन देवो यात् भुवना विपश्यन् स्वाहा आसत्येन वर्तमानो निवेशन् नमृतमर्तिं च हिरण्येन सवितार्थेन देवो यात् भुवना विपश्यन् स्वाहा आसत्येन स वर्तमानो निवेशेन नमृतमर्तिं च हिरण्येन सवितार्थेन देवो यात् भुवना विपश्यन् स्वाहा आसत्येन वर्तमानो निवेशन् नमृतमर्तिं च हिरण्येन सवितार्थेन देवो यात् भुवना विपश्यन् स्वाहा आसत्येन स वर्तमानो निवेशेन नमृतमर्तिं च हिरण्येन सवितार्थेन आसत्येन स वर्तमानो निवेशेन नमृतमर्तिं च हिरण्येन सवितार्थेन देवो यात् भुवना विपश्यन् स्वाहा अन्तिन्दो दम्मणे मे होदारं विष्णुवे सम्मस्य यज्ञस्य सुकृतस्य स्वाहा रुद्राय प्रदेशे मेघस्तमाय रव्यसे वोते संतमकं प्रदे स्वाहा అదేదా సీతా సూర్యగ్రహ ప్రసాద సిద్ధిరస్తు. తర్వాత చంద్రుడు మనఃకారకుడు, ప్రశాంత జీవితం కలిగించేవాడు. ఎప్పుడైనా కూడా చెప్పినట్టు మన ఇంటికి కూడా ఒక ఆయుష్ అనేది ఉంటుంది, 20 సంవత్సరాల ఆయుష్. ఆ తర్వాత అప్పుడప్పుడు ఇలాంటి శాంతి కార్యక్రమాలు చేసుకుంటే ఇంటికి కూడా మంచి జరుగుతుందని చెప్తాం. కాబట్టి మనసు ప్రశాంతంగా ఉండాలని, తర్వాత మీ కుటుంబం అంతా సంరక్షించాలని, చంద్రుని అనుగ్రహం కలిగి అందరికీ మంచి జరిగి ఎలాంటి కల్మషం లేని వాళ్ళే మనకు పరిచయం కావాలి. అరిష్టేతు సంప్రాప్తే చంద్ర హోమాంచ కారయేత్ చంద్ర ధ్యానం ప్రవక్ష్యామి మనః
पीडोप पीडोप शान्तये शान्तये चन्द्राय नमः चन्द्राय नमः ओम आप्याय स्वसमेतु ते विश्वतः समवृष्टियं भवावाजः संगते स्वाहा ओम आप्याय स्वसमेतु ते विश्वतः समवृष्टियं भवावाजः संगते स्वाहा ओम आप्याय स्वसमेतु ते विश्वतः समवृष्टियं भवावाजः संगते स्वाहा ओम आप्याय स्वसमेतु ते विश्वतः समवृष्टियं भवावाजः संगते स्वाहा ओम आप्याय स्वसमेतु ते विश्वतः समवृष्टियं भवावाजः संगते स्वाहा ओम आप्याय स्वसमेतु ते विश्वतः